अङ्गम् हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेवमुकुलाभरणम् तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेय सामे श्रियम् दिशतु सागर संभवाया आ मेलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्वनेत्रम् भूत्यै भवेन् मम बाह्वन्तरेमभुजितश्रितकौसुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे काला लिललितो रसिकैटभावे धाराधरे स्फुरति यातडिदङ्गनेव मातुः समस्तजगताम् महनीय महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् मधुमाथिनि मन्मथेन मय्यापतेत् तदिह मन्थरमीक्षणार्थम् मन्दालसं चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् रविद्विषोऽपि शीलतोक्षणमीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपिययादयाद्रदृष्ट्या श्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिः प्रहृष्टकमलोदर पुष्टिम् कृशिष्ट मम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विशन्ये दुष्कर्म चिराय दूरम् नारायण नय नाम्बुवाह ना ना गीर्देव देति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलय केलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्य श्रुत्यै नमोऽस्तु शुभ कर्म फल प्रसूति प्रत्यै नमोऽस्तु रमणीय गुणादवाय शक्यै नमोऽस्तु शतपत्र निकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाये नमोस्तु नालीकनिपाननाय नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोस्तु सोमामृतसोदराय नमोऽस्तु वल्लभाये नमोऽस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डल नायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शारलायु नमोस्तु देवी भृगुनन्दनाय नमोऽस्तु विष्णुरुरसिस्थितायै नमोस्तु लक्ष्मी कमला नमोस्तु दावादर वल्लभाई नमोस्तु कांति कमले क्षणी नमोऽस्तु भूति भुवन प्रसूति नमो सुदेवादिभिरचिताय नमो सुन्दर वल्लभा सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि विभवानि सरोभाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनि शङ्कर यतु मान्ये सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वाम् हृदयेश्वरी भजे सरसि जनिलये सरोजहस्ते धाणतमाम् सुकगन्धमाल्यशोभे भगवति हरिल्लभे त्रिभुवन भूतिकरि प्रसीद मह्यम् भगवति हरिवल्लभे त्रिभुवन भूतिकरि प्रसीद मह्यम् दिग्धस्तिभिक्कनकुम्भमुखावसृष्टस्वर्वाहि विमल चारु जलप्लुताङ्गी प्रातर्नमामि जगताम् जननी अशेष लोकाधिना छृहिणी अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणा पूरतरङ्गितैरपाङ्गी अवलोकय मा प्रथमं प्रथमम् पात्रम् अकृत्रिमम् दयायाः सुवर्ति य सुधीरमुभिरवधु त्रयी त्रिभुवनमातरं त्रिभुवनमातरम् रमा गुणाधिक गुरुतरभा ಕಮಲದ ಮೊಗದೋಳೆ ಕಮಲದ ಕಣ್ಣೋಳೆ ಕಮಲವ ಕೈಯಲ್ಲಿ ಹಿಡಿದೋಳೆ ಕಮಲದ ಮೊಗದೋಳೆ ಕಮಲದ ಕಣ್ಣೋಳೆ ಕಮಲವ ಕೈಯಲ್ಲಿ ಹಿಡಿದೋಳೆ మొగదోళె కమలద కన్నోలే కమలవా ಕಮಲದ ಮೊಗದೋಳೆ ಕಮಲದ ಕಣ್ಣೋಳೆ ಕಮಲವ ಕೈಯಲ್ಲಿ ಹಿಡಿದೋಳೆ ಕಮಲನ